ममोपात समस्त दुरिदक्षय परमेश्वर श्रीपरमेश्वरप्रीत्यर्थं शुभे शोभने मुहूर्ते अध्यभ्यं मन कल्पे, स्वेधवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतिधतमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतकण्ठे मेरो दक्षिणे पास्वे सहाप्ते अस्मिन् वर्धमाने व्यावहारिके प्रभवादिषष्ठिसंवत्सराणां मध्ये संवत्सरे उत्तरायणे वसन्तऋथो वैशाखमासे कृष्णवाक्षे त्रयोदसिद्धिधौ मङ्गलवाचनयुक्तायां वारणीनक्षत्रयुक्तायां शुभयोगे शुभकरणे विशेषेण विशिष्टायाम् अस्यां शुभतिधौ श्रीनारायणप्रीत्यर्थम् अस्माकं सखकुटुम्बानां वीर्य विजय आयुलारोग्य अष्ट ऐश्वर्या अभिवृद्ध्यर्थं समस्तमङ्गलावाप्यर्थं समस्ततुरिधोपशान्त्यर्थं धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं यावच्छक्तिध्यान आवाहनादि पूजां करिष्ये